उचित विकल्पं चित्वा लिखत। रामेण इत्यत्र वचनम् अस्ति एकवचनम्। रमासु पदे सप्तमी विभक्तिः अस्ति। फलशब्दस्य प्रथमा बहुवचनं भविष्यति फलानि। गुरुणा इति पदे तृतीया विभक्तिः अस्ति। अद्य रविवासरः अस्ति इत्यत्र अद्य अव्ययम् अस्ति। विद्या माता इव रक्षति वाक्ये एव अव्ययम् अस्ति। Subscribe to the channel and like the video. गच्छतु इत्यत्र गम धातुः अस्ति। लृट् लकारस्य उदाहरणं पठिष्यति अस्ति। अपठत् पदे प्रथम पुरुषः अस्ति। पश्यामः इत्यस्मिन् पदे बहुवचनम् अस्ति। उपस्थितः इति पदे उपसर्गः अस्ति। प्राचार्यः इत्यत्र प्र उपसर्गः अस्ति। शुद्ध वाक्यं समक्षे आम, अशुद्ध वाक्यं समक्षे न इति लिखत। मनोहरः इति पदे दीर्घ संधिः अस्ति। न होगा। स्वागतम् इति पदं यण् संधेः उदाहरणम् अस्ति। आम सही है। जगदीशः पदे व्यञ्जन संधिः अस्ति। आम। द्विगु समासस्य उदाहरणं पंचवटी इति अस्ति। आम। पीताम्बरः इति पदे द्वन्द्व समासः अस्ति। न होगा। महापुरुषः कर्मधारय समासस्य उदाहरणं नास्ति। न होगा। ये कर्मधारय समास का उदाहरण है। युग्म मेलनम कुरुत मनोहरा, इसका सुंदरा होगा। पश्चात, पूर्वम, सूर्योदयः, अरुणोदयः, कठोरः, मृदुः, स्वर्ण, काकः, बालिका, लुब्धा। एक पदेन उत्तराणि लिखत। सर्षाः रसालाः कदा लसन्ति? सर्षा रसालाः वसन्ते लसन्ति। इसको वसन्ते लिखेंगे। भारतीय वसंत गीति कविता कस्मात् ग्रंथात् संकलिता? काकली ग्रंथात् संकलिता। काकली गीत संग्रह कस्य कवेः रचना अस्ति? काकली गीत संग्रह जानकी वल्लभ शास्त्री कवेः रचना अस्ति। इसमें जानकी वल्लभ शास्त्री होगा। श्रुत्वा इति पदे कः प्रत्ययः? कत्वा प्रत्ययः। आदाय पदे कः प्रत्ययः? आदाय पदे लेप् प्रत्ययः। वृक्षाः स्वयं कानि न खादन्ति? वृक्षाः स्वयं फलानि न खादन्ति। ये 2 अंक के प्रश्न है, प्रश्न 6 से, तो इनको हम एक वाक्य में लिखेंगे। कालः कस्य रसं पिबति? कालः क्षिप्रम् अक्रियमाणस्य कर्मणः रसं पिबति। सरोवराणां हानिः कदा भवति? सरोवराणां हानिः मरालैः सह वियोगेन भवति। बालः कदा क्रीडितुम् अगच्छत्? बालः पाठशालागमनवेलायां क्रीडितुम् अगच्छत्। तपोदत्तः केन प्रकारेण विद्याम् अवाप्तुं प्रवृत्तो अभवत्? तपोदत्तः तपश्चर्यया विद्याम् अवाप्तुं प्रवृत्तो अभवत्। तपस्या के द्वारा विद्या प्राप्त करना चाहता था तपोदत्त। जटायोपश्य इति का वदति? जटायोपश्य इति सीता वदति। स्वार्थान्धः मानवः किं करोति? स्वार्थान्धः मानवः पर्यावरणं नाशयति। जो स्वार्थान्ध मनुष्य है वह पर्यावरण का नाश करता है। आरुणेः मतानुसारं मनः कीदृशं भवति? आरुणेः मतानुसारं मनः अन्नमयं भवति। अन्ते तपोदत्तः विद्याग्रहणाय कुत्र गतः? अन्ते तपोदत्तः विद्याग्रहणाय गुरुकुलं गतः। प्रश्न 10 विबध्यमानौ तौ द्वावपि कुत्र गतौ?
विवदमानौ तौ द्वावपि राजकुलं गतौ। बालकः कीदृशं चटकम् अपश्यत्? बालकः चञ्च्वा तृणशलाकादिकम् अददानं चटकम् अपश्यत्। प्रश्न 11 रेखांकित पदानि आधृत्य प्रश्न निर्माणं कुरुत। ग्रामे निर्धना स्त्री अवसत्। इसको प्रश्न बनाएंगे तो निर्धना ये स्त्रीलिंग है, किम शब्द का स्त्रीलिंग लिखेंगे। ग्रामे का स्त्री अवसत्। सूर्योदयात् पूर्वम एव बालिका तत्र उपस्थिता। पंचमी विभक्ति है, किम शब्द की पंचमी लिखेंगे एक वचन। कस्मात् पूर्वम एव बालिका तत्र उपस्थिता। बालिका निर्धन मातुः दुहिता आसीत्। इसमें भी स्त्रीलिंग होगा, किम शब्द का स्त्रीलिंग। मातुः षष्ठी विभक्ति है तो किम शब्द की षष्ठी विभक्ति। बालिका कस्याः दुहिता आसीत्। प्रश्न 12 वाक्यानि कः कं प्रति कथयति लिखत। पुत्रिके नाहं पापकर्मं करोमि। देवेशः कुंभकारः मल्लिकां प्रति कथयति। कुंभकारः मल्लिकां प्रति कथयति ये भी सही है, और देवेशः मल्लिकां प्रति कथयति ये भी ठीक ही है। भो श्रेष्ठिन् नास्ति दोषः ते। जीर्णधनः श्रेष्ठिनं प्रति कथयति। जो श्रेष्ठी शब्द है इसका द्वितीय एकवचन का रूप श्रेष्ठिनम होगा। अहं तुभ्यं तण्डुलमूल्यं ददामि। स्वर्णकाकः बालिकां प्रति कथयति। प्रश्न 13 अधोलिखित वाक्यानां वाच्य परिवर्तनं कुरुत। अहं पुस्तकं पठामि, इसको कर्मवाच्य में परिवर्तित करना है। मया पुस्तकं पठ्यते। बालिकया गीतं गीयते, इसको कर्तृवाच्य में बदलना है। बालिका गीतं गायति। सह भवति भाववाच्य। तेन भूयते। फिर प्रश्न 14 प्रश्नपत्रे समागतान् श्लोकान् विहाय स्वपाठ्यपुस्तकात् एकं श्लोकं लिखत। पूर्ण सही श्लोक है तो 2 अंक मिलेंगे, नहीं तो नहीं मिलेंगे। प्रश्न 15 अधोलिखितेषु अशुद्धकारक वाक्यानां शुद्धिः करणीया। गुरुं नमः। नमः के योग में चतुर्थी होती है। गुरवे नमः। वृक्षस्य पत्राणि पतन्ति। अलग होने के योग में पंचमी होती है। वृक्षात् पत्राणि पतन्ति। अहं पुस्तकं पठति। अहं पुस्तकं पठामि होगा। अहं के साथ में उत्तम पुरुष का क्रिया लगेगी पठामि। प्रदत्त शब्दैः रिक्तस्थानपूर्तिः करणीया। कोऽपि चत्वारः। अभिज्ञान शाकुन्तलं कालिदासस्य रचना अस्ति। प्रयत्नेन किं न सिद्धं भवति। परोपकाराय सतां विभूतयः। अहं तु आत्मानं विनोदयिष्यामि। माहेश्वर सूत्राणां संख्या 14 अस्ति। अधोलिखितानि वाक्यानि कथाक्रमानुसारेण लिखत। इसमें सबसे पहले जो कहानी में हुआ है सबसे पहले लिखेंगे उस वाक्य को। सबसे पहले इन चारों वाक्यों में मल्लिका पूजार्थम मोदकानि रचयति। फिर उसके बाद दूसरा वाक्य सा सखी भी सह तीर्थयात्रायै काशी विश्वनाथ मंदिरम गच्छति। तीसरा वाक्य चंदनस्य पत्नी तीर्थयात्रां समाप्य गृहं प्रत्यागच्छति। चौथा वाक्य उभौ नन्दिन्याः सर्वविध परिचर्यां कुरुतः। गद्यांशं पठित्वा प्रश्नानाम् उत्तराणि संस्कृत भाषायां लिखत। कस्मिन्नेव ग्रामे एका अपरा लुब्धा वृद्धा न्यवसत्। अब इसमें ग्राम का नाम तो लिखा नहीं है तो लिखेंगे तस्मिन्नेव ग्रामे। कस्मिन्नेव की जगह तस्मिन्नेव ग्रामे एका अपरा लुब्धा वृद्धा न्यवसत्। स्वसुता किमर्थं नियुक्ता। स्वसुता तण्डुल रक्षार्थं नियुक्ता।
सा तस्य स्वर्णकाकस्य किं ज्ञातवती? सा तस्य स्वर्णकाकस्य रहस्यं ज्ञातवती। फिर अथवा का स्वल्पलाभाय जनाः कानि नाशयन्ति? स्वल्पलाभाय जनाः बहुमूल्यानि वस्तूनि नाशयन्ति। जनाः केषां विषाक्तं जलं नद्यां निपातयन्ति? जनाः यन्त्रागाराणां विषाक्तं जलं नद्यां निपातयन्ति। भवति पदे कः पुरुषः अस्ति? भवति पदे प्रथमः पुरुषः अस्ति। पद्यांशं पठित्वा प्रश्नानाम् उत्तराणि संस्कृतभाषायां लिखत। कः स्वयमेव अम्भः न पिबन्ति? नद्यः स्वयमेव अम्भः न पिबन्ति। वृक्षाः स्वयं किं न खादन्ति? वृक्षाः स्वयं फलानि न खादन्ति। परोपकाराय इति पदे का विभक्तिः अस्ति? परोपकाराय इति पदे चतुर्थी विभक्तिः अस्ति। अथवा का गुणाः केषु गुणाः भवन्ति? गुणाः गुणज्ञेषु गुणाः भवन्ति। के निर्गुणं प्राप्य दोषाः भवन्ति? गुणाः निर्गुणं प्राप्य दोषाः भवन्ति। प्राप्य इत्यस्मिन् पदे कः विप्रत्ययः अस्ति? ल्यप् प्रत्ययः अस्ति। प्रश्न 20 नाट्यांशं पठित्वा प्रश्नानाम् उत्तराणि संस्कृतभाषायां लिखत। भगवन् वन्दे इति कः वदति? भगवन् वन्दे इति श्वेतकेतुः वदति। असितः कस्य यो अनिष्टः तत्मनः? असितः अन्नस्य यो अनिष्टः तत्मनः। वन्दे इति पदे कः लकारः अस्ति? वन्दे इति पदे लट् लकारः अस्ति। ये वन्द धातु है, आत्मनेपदी लट् लकार है इसमें, और उत्तम पुरुष के एक वचन में वंदे यह बनता है। वंदे अर्थात अहम वंदे। अथवा का पहला प्रश्न, किं सिक्ताभिः एव सेतु निर्माणं करिष्यसि इति कः कथयति? इति तपोदत्तः कथयति। काः जलप्रवाहे न स्थास्यन्ति? सिक्ताः जलप्रवाहे न स्थास्यन्ति। शिलानाम् आवश्यकता किमर्थं भवति? शिलानाम् आवश्यकता सेतुनिर्माणार्थं भविष्यति। प्रश्न 21 अपठित गद्यांशं पठित्वा प्रश्नानाम् उत्तराणि संस्कृतभाषायां लिखत। अद्य विश्वस्य भयङ्करः सङ्कटः कः अस्ति? अद्य विश्वस्य भयङ्करः सङ्कटः आतङ्कवादः अस्ति। कस्मात् कारणात् विश्वस्तरे विनाशः अभवत्? आतङ्कवाद कारणात् विश्वस्तरे विनाशः अभवत्। सर्वे देशैः मिलित्वा इदानीं किं करणीयं? सर्वैः देशैः मिलित्वा इदानीम् आतङ्कवाद समस्या समाधानाय प्रयत्नाः करणीयाः। आतङ्कवाद समस्या कारणात् के अनाथाः अभवन्? आतङ्कवाद समस्या कारणात् बालाः अनाथाः अभवन्। स्वप्राचार्यस्य कृते अवकाशार्थं प्रार्थनापत्रं लिखत। अधोलिखितेषु एकं विषयं स्वीकृत्य संस्कृतभाषायां निबन्धं लिखत। महाकविः कालिदासः उद्यानं, संस्कृत भाषायाः महत्वम और पर्यावरणम, इसमें से कोई एक विषय पर बिल्कुल सही निबंध लिखा होगा, कोई अशुद्धि नहीं होगी तो पूरे अंक मिलेंगे, अथवा अशुद्धि के अंक कट जाएंगे। तो सभी अपना प्रश्न पत्र चेक कर लें। जयतु संस्कृतम, जयतु भारतम।